श्रीनिवासाय नित्याय परमात्मने नाथाय ते नमः। वैमान्याः वेदव्यास राष्ट्रीय प्राच्य विद्या गवेषणा केंद्र पक्षतः समायोजितायाः भारतीय ज्ञान परंपरा इति कार्यक्रमस्य सभापतयः बहूनां विश्वविद्यालयानां कुलपतिचराः भारतायनं विश्वायनं प्रभृतीनां महाकाव्यानां रचयितारः वाग्मिनः भारतमातुः योग्यपुत्रेषु अन्यतमः आचार्यः हरिकृष्ण सत्पथी महोदयाः जेषाम् अनुप्रेरणया जेषाम् आशीर्वादेन अयं कार्यक्रमः प्रचलति। कार्यक्रमस्य प्रारम्भे तेषां चरणकमलयोः नतिततिः विनिवेदयामि। यद्यपि इदानीं ते अनुपस्थिताः सन्ति, अस्तु। पुनश्च अपरे जे अस्माकम् आचार्याः भवन्ति श्री जगन्नाथ संस्कृत विश्वविद्यालयात् लब्धवसराः साहित्यशास्त्री सुकृतभरी परिश्रमाः प्रमोद चंद्र मिश्र महोदयाः कवि कोकिलाः कवि तल्लजाः ते अपि अद्य केनचित् कारणवशात् अद्य अनुपस्थिताः सन्ति। अस्तु, तेषामपि अत्र कार्यक्रमस्य प्रारम्भे अहं स्वागतं करोमि। भवन्तः जानन्ति कार्यक्रमस्य प्रारम्भे वैदिकमङ्गलाचरणं कुर्वन्ति शृङ्गेरीतः अस्माकम् अनुजकल्पः दुर्गाशरण रथमहोदयः। इदानीम् अहम् अनुरुन्धे दुर्गाशरण रथमहोदयान् ते वैदिकवाक्येन अस्य कार्यक्रमस्य प्रारम्भं कुर्वन्तु। दुर्गाशरण। श्री गुरुभ्यो नमः। हरिः ओम्। पावकानः सरस्वती वाजेभिर्वाजिनीवती यज्ञं वष्टुधिया वसुः प्रणो यच्छत्वर्यमा सरस्वती प्रवाग्देवी वितारं च वाजिनं पुनः हरिः ओम्। धन्यवादाः दुर्गाशरण रथमहोदयाः। भवन्तः सर्वे जानन्ति जे तावत् संस्कृतं सम्यक् न जानन्ति ते संस्कृतस्य अपप्रचारं कुर्वन्ति। अद्य अस्माकम् आलोच्य विषयः वर्तते तत्र संसदि संस्कृत विरोधी तर्कस्य प्रतिपादाय संवादगोष्ठी। भवन्तः सर्वे जानन्ति तत्र लोकसभायाम् अस्माकं वाचस्पति महोदयेन ओम बिर्ला महोदयेन तत्र सूचितं कार्यक्रमस्य अर्थात् लोकसभायां यत्किमपि कार्यक्रमः भवति या चर्चा भवति तासां चर्चाणां तत्र अनुवाद कर्तुम् अनुवाद साहित्यरूपेण वा अनुवाद माध्यमेन तत्र ये जनाः सन्ति तेषां कृते अनुवाद व्यवस्था वर्तते भवेयुः इति हेतोः तत्र बोडो डोगरी मैथिली मणिपुरी उर्दू संस्कृतम् एवं प्रकारेण तत्र षट् भाषाणां तत्र संयोजनं भविष्यति इति तत्र सूचना आसीत्। अर्थात् तत्र आसां भाषाणां तत्र संयोजनं भविष्यति अर्थात् लोकसभायां यत्किमपि भविष्यति तत्र बोडो डोगरी मैथिली मणिपुरी उर्दू संस्कृत भाषया तत्र अनुवाद भविष्यति। इतः पूर्वं भवन्तः जानन्ति आङ्ग्लभाषया हिंदी भाषया तु भवत्येव। पुनश्च तत्र गुजराती मराठी बांग्ला एवं प्रकारेण तत्र भाषाः आसन्।
अत्र षड्भाषाणां संयोजनार्थं तत्र प्रस्तावः आसीत्। अस्मिन् प्रसंगे तत्र डीएमके इति राजनैतिकदलस्य कश्चन एमपी मेंबर ऑफ पार्लियामेंट दयानिधि मारन ते आपत्तिं कृतवन्तः। तेषाम् आपत्तिः आसीत्, तेषां विरोधः आसीत् यत् संस्कृतम् इदानीं कतिपयाः जनाः जानन्ति, व्यवहरन्ति, पठन्ति। 2011 जनगणना अनुसारं तत्र 78,000 इति प्रायतः जनाः तत्र संस्कृतं वक्तुं पारयन्ति वा संस्कृतं जानन्ति इति तेषां युक्तिः आसीत्। इति हेतोः संस्कृतभाषया कथं तत्र संसदः कार्यक्रमस्य अनुवाद भवेत्, अनेन तत्र अर्थस्य अपचयः भविष्यति इति तेषां युक्तिः आसीत्। तस्य तेषां युक्तिखण्डनार्थम् अस्माकं वाचस्पति महोदयेन तत्र उपस्थापितं संस्कृतं भवति भारतस्य मूलभाषा भवति संस्कृतं। तर्हि भवान् कुत्र निवसति, संस्कृतम् इदानीं भवान् विरोधं करोति। एवं प्रकारेण तत्र चर्चा अभवत्। अस्मिन् प्रसंगे अद्य वयम् आलोचयामः। अस्माभिः सह अत्र आधारपुरुषरूपेण वा अत्र संवादगोष्ठ्याम् अत्र अस्माभिः सह संयोजिताः सन्ति। तत्र कमला नेहरू महाविद्यालयात् न्यूडेल्ली तः सरिता शर्मा महोदयाः, व्यासश्री परिवार पक्षतः तासाम् अहं स्वागतं करोमि, अभिवन्दनं च करोमि। पुनश्च अस्माभिः सह सन्ति केन्द्रीय संस्कृत विश्वविद्यालयात् सदाशिव परिसरात् प्रोफेसर सुशांत कुमार राज महोदयाः, तेषामपि अत्र अहं स्वागतं करोमि, अभिनन्दनं करोमि। अपि च चक्रधर बेहरा महोदयाः आचार्याः पाण्डिचेरी विश्वविद्यालयतः अस्माभिः सह संयोजिताः सन्ति। पुनश्च विश्वभारती विश्वविद्यालयात् शान्तिनिकेतनतः अस्माभिः सह संयोजिताः भविष्यन्ति। इदानीं ते अनुपस्थिताः सन्ति मन्ये। तत्र निरञ्जन जेना महोदयाः अत्र कार्यक्रमे अस्मि महोदय, अहम् उपस्थितः अस्मि। अस्तु। तत्र निरञ्जन जेना महोदयाः आचार्याः विश्वभारती विश्वविद्यालयात् अत्र संयोजिताः सन्ति। महत् सौभाग्यम् अद्य अस्माकं जे अत्र कृतभूरि परिश्रमाणः विद्वांसः अस्माभिः सह संयोजिताः सन्ति। अत्र वयम् आलोचयामः। तत्र 10 निमेषं यावत् अहम् आह्वयामि। तत्र एकं विषयम् आधारीकृत्य वा अस्माकं यः विषयः वर्तते संसदि संस्कृत विरोधी तर्कस्य प्रतिवादाय संवादगोष्ठी, अस्मिन् विषये आलोचनार्थम् अहं 10 निमेषार्थं कालः अस्माभिः निर्धारितः। इति हेतोः इदानीम् अहम् अनुरुन्धे वा इदानीम् अहम् आह्वयामि। आदौ तत्र दिल्लीतः अस्माभिः सह संयोजिताः सन्ति कमला नेहरू महाविद्यालयात् तत्र प्रोफेसर सरिता शर्मा महोदयाः इदानीं भवतीनां विषयम् उपस्थापयन्तु। इदानीं या चर्चा भवति संसदि, सा चर्चा कथम् अस्माभिः स्वीकरणीया वा संस्कृतस्य प्रचारार्थं संस्कृतस्य विकासाय अस्माकं किं करणीयम्, अस्मिन् विषये भवतीनां किम् अभिमतम्, अस्मिन् विषये भवत्यः उपस्थापयन्तु। आचार्यः। धन्यवादः महोदय। सर्वेभ्यः नमो नमः। ईशावास्योपनिषदि कथ्यते ओम ईशावास्यमिदं सर्वं यत्किंच जगत्यां जगत् तेन त्यक्तेन भुञ्जीथाः मा गृधः कस्य स्विद्धनम्। यह जो मंत्र है यह समग्र विश्व के लिए संस्कृत भाषा का स्वरूप प्रस्तुत करता है। आज के समय जब विश्व युद्ध से ग्रस्त है, आज के समय जब विश्व में हर तरीके का आतंकवाद फैला हुआ है, आज के समय जब विश्व में
आर्थिक उपनिवेशवाद फैला हुआ है। संस्कृत इकलौती ऐसी भाषा है जिसका साहित्य विश्व को मार्गदर्शन प्रदान करता है। संस्कृत भाषा में पर्यावरण संरक्षण की चर्चा है। संस्कृत भाषा में वसुधैव कुटुंबकम की चर्चा है। माता भूमि पुत्रोहम पृथिव्याम, इस प्रकार की देववाणी है संस्कृत। और नदियों के संरक्षण की चर्चा की जाती है संस्कृत भाषा में। विश्व के प्राचीनतम संस्कृति जो है वह संस्कृत भाषा में पनपी है, फली फूली है, वैदिक संस्कृति। और ऐसी संस्कृत भाषा का भारत देश की जो कि इसका उत्पत्ति स्थान है, भारत देश की संसद में किया गया अपमान बिल्कुल भी सहने लायक नहीं है। और इस अपमान के प्रति हम संस्कृत जानने वालों का, हम संस्कृत के जिज्ञासुओं का क्या कदम उठाना चाहिए, इसके लिए मैं ध्यान आकर्षण करने के लिए जिस सांसद ने ऐसा कहा उनके पूर्व कृत्यों का उल्लेख करना चाहूंगी। दयानिधि मारन एक ऐसे परिवार से संबंधित है जो इंटरकास्ट सेल्फ रिस्पेक्ट मैरिजेस करते हैं, इंटरकास्ट शादियां करते हैं, जो 2G स्कैम में संबंधित पाए जाते हैं, जिन्होंने अनेक प्रकार के सोशल रिफॉर्म्स करने का बीड़ा तो उठा लिया लेकिन वो एंटी सोशल कार्य करते हुए पाए गए हैं। दयानिधि मारन के विषय में 2019 में उन्होंने एक स्टेटमेंट दी थी कि उत्तर प्रदेश और बिहार के नागरिक तमिलनाडु में टॉयलेट की सफाई करते हैं। वस्तुतः इतनी छिछोरी स्टेटमेंट देने का उद्देश्य उनका यही था कि राजनीतिक रूप से वो अपनी खोई हुई पकड़ को पुनः प्राप्त करें। वैसी ही छिछोरी स्टेटमेंट, वैसी ही निम्न स्तर की स्टेटमेंट संस्कृत भाषा को लेकर के दी गई है। राज्यसभा, लोकसभा जैसे स्थान पर जहां सांसद चुन करके आते हैं, वो देश का प्रतिनिधित्व, देश के स्थान स्थान का लोक का प्रतिनिधित्व करते हैं। वो स्वयं कह रहे हैं कि 75,000 लोग ये भाषा बोल रहे हैं। तो यदि वो हमें अल्पसंख्यक भी समझते हैं संस्कृत भाषा भाषियों को, तो अल्पसंख्यक समुदाय के हितों का हनन करने का उन पर आरोप लगाया जाना चाहिए। ऐसे सांसद को लोक प्रतिनिधित्व क्यों मिलना चाहिए जो लोगों की भाषा को ही तिरस्कृत करता है? तमिलनाडु में मदुरई में मीनाक्षी मंदिर है, रामेश्वरम में मंदिर है, हिंदू रहने वाले लोग हैं, हिंदू धर्म में संस्कारित लोग हैं। और संस्कृत न केवल धर्म की भाषा है अपितु इस राष्ट्र की भी प्राचीनतम भाषा है, विश्व की प्राचीनतम भाषा है। इस भाषा का अचानक से यूं ही अपमान कर देना लोकसभा में, उनको बहुत बड़ा एक्शन लिया जाना चाहिए। ओम बिरला महोदय ने जिस प्रकार से उनको सुनाया वह तो बहुत कुछ कह दिया उन्होंने, किंतु वह पर्याप्त नहीं है। हम चाहते हैं ये जो संस्कृत भाषा भाषियों के संवैधानिक अधिकारों का उल्लंघन किया गया है। जो सांसद थे दयानिधि मारन, उन्होंने हमारी अभिव्यक्ति के अधिकार का भी उल्लंघन किया है। संविधान मनुष्य को अपनी पसंद की भाषा में बोलने का अधिकार देता है, सुनने का अधिकार देता है। तो जब लोकसभा में इस भाषा में, बाकी 5 भाषाओं के विषय में उन्हें कोई आपत्ति नहीं थी, किंतु विशेषतः संस्कृत भाषा के प्रति आपत्ति थी, क्योंकि उनके परिवार की परंपरा रही है उत्तर भारतीयों की परंपराओं से अपने आप को अलग रखना, उनको निम्न दिखाना। तो इस प्रकार का जो उन्होंने अपना परिचय दिया है, इसके लिए तो संवैधानिक रूप से उन पर कोई ना कोई गतिविधि होनी चाहिए। और संस्कृत के परिवार के जितने भी लोग हैं, संस्कृत पढ़ने वाले, बोलने और सुनने वाले जितने भी जो हमारे लोग हैं, पूरे भारत में व्याप्त है, पूरे विश्व में संस्कृत की एक परंपरा चल रही है। ऐसे सभी लोगों से हम अनुरोध करेंगे कि ऐसे सांसद का घोर विरोध किया जाना चाहिए, क्योंकि वो खुले घूम रहे हैं। जब उन्होंने बिहारी और यूपी के नागरिकों को कहा कि वो तो टॉयलेट साफ करने तमिलनाडु में जाते हैं, तब भी कोई कुछ नहीं बोल पाया। जब वो संस्कृत का अपमान करते हैं, संस्कृत को क्यों बोलचाल की भाषा समझा जाए, वह तो मृत भाषा, इस प्रकार की उनकी अवधारणा है, तब भी हम विरोध ना करें, तो ये हमारे लिए एक अपमान का विषय है। हमारे पास इतनी क्षमता है कि हम अपना विरोध दिखा सकें। हम अपनी भाषा की रक्षा के लिए अगर खड़े नहीं होंगे तो वो जो धर्म की रक्षा जो नहीं करता, तो धर्म उसकी रक्षा नहीं करता। वैसे ही संस्कृत भाषा के लिए यदि हम खड़े नहीं होंगे, संस्कृत जानने, कहने, सुनने वाले लोग, तो इसी प्रकार संस्कृत का अपमान होता रहेगा। एक तरफ संसद में ऐसे सांसद हैं जो संस्कृत भाषा में शपथ लेते हैं, जो भारतीय संस्कृति की रक्षा के लिए, जो भारतीय संस्कृति के बचाव के लिए अग्रसर हैं, और एक तरफ ऐसे दुष्ट लोग भी हैं जो संस्कृत भाषा के अस्तित्व को ही खत्म कर देना चाहते हैं। क्या भाषा लोगों की संख्या से जुड़ी होती है? यदि हाँ, तो इस देश का बहुसंख्यक समुदाय संस्कृत का प्रयोग अवश्य करता है, किसी भी रूप में करे,
किताबों में पढ़ी जाने वाली भाषा नहीं है। संस्कृत भाषा संस्कारों की भाषा है। किसी भी हिंदू का, किसी भी सनातनी का, किसी भी आर्य समाजी का जब कोई संस्कार किया जाता है तो वो संस्कार के मंत्र किस भाषा में है? संस्कृत भाषा में होते हैं। संस्कृत भाषा में ही हम अपने जीवन के समस्त कर्तव्यों का निर्वहन करते हैं। यह पूजा पाठ की भी भाषा है, यह उपासना की भी भाषा है, यह मनुष्य को देवत्व की ओर ले जाने वाली भाषा है, यह सकल विश्व को एक समुदाय के रूप में शिक्षा देने वाली भाषा है। और ऐसी भाषा का अपमान करना बिल्कुल असह्य होना चाहिए। हमें मिलकर संस्कृतज्ञों को एकजुट होकर के जो आज ये कदम उठाया गया है, ये पैनल परिचर्चा का, इसके लिए तो बहुत बहुत बधाई देती हूँ मैं व्यास श्री परिवार को कि आपने इस एक डिस्कशन को शुरू कर दिया। चुपचाप अपमान सह लेना, चुपचाप हमारी माँ का, मातृभाषा का अपमान सह लेना, और वो भी ऐसे समय पे जब अभी अभी हमने मातृभाषा दिवस मनाया है। बंधुओं, बांग्लादेश में जो पाकिस्तान से जो अलग हुआ था बांग्लादेश, उसमें मातृभाषा आंदोलन का बहुत बड़ा महत्व था। पाकिस्तान की भाषा उर्दू थी और जब बांग्लादेश पाकिस्तान से जुड़ा हुआ था, उन्होंने उर्दू से उस क्षेत्र को प्रभावित करने का जो राजनीतिक कानून लागू किया था, उसके विरोध में, बांग्ला भाषा के प्रयोग के समर्थन में आंदोलन खड़ा हुआ, मातृभाषा आंदोलन। और उसी आंदोलन के परिणाम स्वरूप बांग्लादेश एक अलग राज्य के रूप में विकसित हुआ, अलग राष्ट्र रूप में उसका निर्माण हुआ। तो एक छोटे से बांग्लादेश में इतनी ताकत है, और हम किस तरह से हम अपने आप को हम संस्कृत की रोजी रोटी खाते हैं, हम संस्कृत का जीवन जीते हैं, और हम संस्कृत के लिए यदि नहीं खड़े होंगे, यदि हम नहीं बोलेंगे तो कोई नहीं बोलेगा। मेरे विचार में संस्कृत के शिक्षकों को, संस्कृत के छात्रों को, संस्कृत के विश्वविद्यालयों को, संस्कृत के प्रति अनुराग रखने वालों को और हिंदू धर्म और संस्कृति के प्रति अनुराग रखने वालों को इस विषय पे बहुत कठोर एक आंदोलन खड़ा कर देना चाहिए कि कैसे कोई सांसद, कैसे कोई लोक प्रतिनिधि संसद में, जहां प्रत्येक मनुष्य का प्रतिनिधित्व होता है, इस राष्ट्र का जो भी राष्ट्रीय है उस प्रत्येक नागरिक का प्रतिनिधित्व होता है, वहां वो हमारे नागरिक समानता के अधिकार को भी चैलेंज करते हैं। जब 8वीं अनुसूची में, संविधान की अनुसूची में अन्य भाषाओं के साथ साथ संस्कृत भाषा है, तो क्यों कर हमारी भाषा को अन्य भाषाओं से अलग समझा जाए? क्यों हमारे साथ ऐसा भेदभाव किया जाए? हमारा माननीय संसद से अनुरोध है कि ऐसे सांसद की सदस्यता समाप्त कर देने की कोई प्रक्रिया है तो जरूर उसका पालन किया जाए, अन्यथा उनको निलंबित अवश्य किया जाए, क्योंकि ऐसी सजा तो उनको मिलनी चाहिए जो उन्होंने देश में एक विरोधाभास सा खड़ा कर दिया है। केवल मेरी ही संस्कृति श्रेष्ठ है, केवल मेरी ही भाषा श्रेष्ठ है, केवल मेरी ही जाति श्रेष्ठ है, केवल मेरा ही कुल श्रेष्ठ है, इस प्रकार की परंपरा जो है वो अच्छी नहीं होती। भारत एक मल्टीकल्चरल सोसाइटी है और यहाँ सबसे पुरानी जो संस्कृति है वो संस्कृत भाषियों की संस्कृति है। वैदिक कालीन संस्कृति, पौराणिक संस्कृति, रामायण कालीन संस्कृति, महाभारत कालीन संस्कृति, ये बौद्ध संस्कृति, जैन संस्कृति, ये सब ग्रंथ संस्कृत भाषा में अधिकांशतः लिखे गए। और यदि इस देश को ही समाप्त करना है तब तो संस्कृत को समाप्त कर देना चाहिए। तो विरण को राष्ट्र भी मानती हूँ। जो दयानिधि जी ने कहा, यदि ऐसे लोग में आए तो आज ये उनके राज्य से किस प्रकार प्राचीन भारत की संस्कृति एवं संस्कृत भाषा को नष्ट किया जाएगा। जब वो मौखिक रूप से कह रहे हैं, एक सांसद होकर कह रहे हैं कि इस भाषा की कोई आवश्यकता नहीं है, तो यदि उनके पास सत्ता की चाबी आ जाए तो ऐसे लोग इस भाषा को नष्ट करने के लिए क्या नहीं कर देंगे। और पिछले समय में हुआ भी है। मैं दिल्ली में रहती हूँ और दिल्ली की सबसे बड़ी समस्या है 9वीं कक्षा से संस्कृत की पढ़ाई बंद हो जाना। दिल्ली में 8वीं कक्षा तक तो त्रिभाषा सूत्र को लागू किया गया था और 8वीं कक्षा के बाद 9वीं और 10वीं में हिंदी और अंग्रेजी पढ़ाई जाती है, संस्कृत है ही नहीं। सरकारी विद्यालयों में संस्कृत उन्हीं बच्चों को दी जाती है 11वीं और 12वीं में जो अंग्रेजी में 10वीं में फेल हो जाते हैं। तो ये साजिशन संस्कृत भाषा को नष्ट किया गया। ऐसा अन्य राज्यों में नहीं है, हरियाणा में, राजस्थान में, उत्तर प्रदेश आदि राज्यों में ऐसी स्थिति नहीं है, किंतु दिल्ली में ऐसा प्रयोग किया गया था। राष्ट्रीय शिक्षा नीति के प्रावधान के अनुसार अब आगे भी संस्कृत भाषा पढ़ाई जाएगी, 10वीं तक त्रिभाषा को लागू किया जाएगा। ऐसी नीतियों को जब सरकार ला रही है, सरकार इस भाषा के संरक्षण का प्रयास कर रही है, संस्कृत के द्वारा राष्ट्र के विकास का प्रयास कर रही है,
ऐसे समय में इन लोगों के ये बयान न केवल हमारा मनोबल गिराते हैं बल्कि हमारे अंदर की भावना को जागृत करते हैं कि अब हमें सत्याग्रही हो जाना चाहिए, अब हमें आंदोलनोन्मुख हो जाना चाहिए। संस्कृत के का अपमान करके उन्होंने केवल और केवल अपने लिए एक अपने लिए एक उन्होंने बुरा समय बुला लिया है। दयानिधि का नाम जो है वो उस दयानिधि का नाम सुनते ही हमें समास याद आ जाता है। जिस व्यक्ति के नाम में संस्कृत छिपी हुई है, जिस व्यक्ति के परिवार ने संस्कृत का विरोध अवश्य किया है लेकिन नाम उन सबके संस्कृत बेस्ड ही है, तो ऐसे लोगों को संसद में प्रतिनिधित्व का अधिकार नहीं होना चाहिए। संवैधानिक अधिकारों का उन्होंने हमारे उल्लंघन किया है, हमारी अभिव्यक्ति के अधिकार को, हमारी भाषा के चयन के अधिकार को उन्होंने रोका है, संस्कृत जानने वालों की भावनाओं को उन्होंने उत्पीड़ित किया है। और यदि उनके अनुसार माइनॉरिटी ही हैं हम लोग, 75,000 ही लोग हैं संस्कृत भाषा जानने वाले, तो उन्होंने माइनॉरिटी के अधिकारों का भी उल्लंघन किया है। और इस देश में माइनॉरिटी को तो बड़ा समझा जाता है, तो हमारे अधिकारों का उल्लंघन करने के कारण उनको तुरंत प्रभाव से लोकसभा की सदस्यता तो उनकी छीन लेनी चाहिए और आगे के लिए भी सबक मिल जाए। सबसे आसान काम इस देश में है हिंदू संस्कृति को, हिंदू परंपरा को, हिंदू भाषा को, सनातनी को और संस्कृत को अपशब्द कह देना। लेकिन ऐसी टॉलरेंस नहीं होनी चाहिए। यद्यपि हम कहते हैं कि सहनशीलता में शक्ति है, किंतु इस प्रकार की सहनशीलता तो सहने लायक नहीं है। हमारी संस्कृत हमारे लिए अन्नपूर्णा देवी के समान है। इसलिए हम तो आप सभी से आग्रह करेंगे कि आप अपने अपने स्थानों पर अपने अपने छात्रों के बीच, अपने अपने अध्यापक वृंदों के बीच में इस घटना की चर्चा कीजिए, इस पर वाद विवाद करवाइए, इस पर ट्वीट करवाइए, इस पर सोशल मीडिया पे उनके खिलाफ आंदोलन खड़ा कीजिए। हम भी करते हैं और आप सब कीजिए और हम उन्हें दिखा दें कि हमारी संख्या 75,000 नहीं है। इस देश के, राष्ट्र के प्राण में संस्कृत बची है। जितने भी भारत के लोग हैं, चाहे वो किसी भी संप्रदाय से संबंधित हो, कहीं ना कहीं संस्कृत उनकी प्राचीनता में बसी हुई है। इसलिए उनको उठ के आगे आना चाहिए। यदि हम अपनी माँ की, अपनी राष्ट्र की रक्षा चाहते हैं, अपने भारत माता की रक्षा करना चाहते हैं, अपनी भारतीय संस्कृति की रक्षा करना चाहते हैं, तो आज ये सही समय है। आज हमें उठकर उस शत्रु की ललकार का जवाब देना चाहिए। मेरे मत में ऐसा ही मैं कहना चाहूंगी। मेरा समय भी पूर्ण हो गया है। यदि कोई प्रश्न, कोई जिज्ञासा हो तो आप पूछ सकते हैं। धन्यवाद। धन्यवादाः सरिता शर्मा महोदयाः। भवत्यः सम्यक् रूपेण अत्र उपस्थापितवत्यः। संस्कृतं ये तावत् विरोधं करिष्यन्ति, वयं सर्वे तेषां तस्य विरोधं वयं कुर्मः। यतोहि मातृभाषायाः संरक्षणं, मातृभूमेः संरक्षणम् अस्माकं परमं कर्तव्यं, चरमं कर्तव्यं भवति। यतोहि वयं सर्वे संस्कृतज्ञाः, संस्कृतम् अध्ययनं कृत्वा वयं जीवामः, खादामः इति हेतोः ये तावत् संस्कृतविषये न जानन्ति, अज्ञाः, मूर्खाः, ते केवलम् एवं प्रकारेण वक्तुं पारयिष्यन्ति, अन्यथा न कोऽपि एवं प्रकारेण कथयितुं समर्थ भवेत्। भवन्तः जानन्ति तत्र चाणक्यस्य एकः श्लोकः वर्तते, न वेत्ति योजस्य गुणः प्रकर्षं सतं सदा निन्दति नात्र चित्रं यथा किराति करिकुंभ लब्धां मुक्तां परित्यज्य बिभर्ति गुंजाम। अर्थात योजस्य गुणं न जानाति स तस्य निन्दां करिष्यति इत्यत्र आश्चर्यस्य कोऽपि विषयः नास्ति। अस्तु, महोदयानां कृते अहं व्यासश्री परिवारपक्षतः साधुवादं कृतज्ञतां विनिवेदयामि। महोदयाः सम्यक् रूपेण तासां मतं, तासां तत्र युक्तिः, तत्र भाविनी काले संस्कृतस्य कथं संरक्षणं भवेत्, यः संस्कृतस्य निन्दां करोति तस्मिन् विषये अस्माभिः किं करणीयम् एवं प्रकारेण ताः महोदयाः सर्वम् अत्र उपस्थापितवन्तः इति हेतोः व्यासश्री परिवारपक्षतः महोदयानां कृते साधुवादं कृतज्ञतां विनिवेदयामि। पुनश्च अस्माभिः सह ये संयोजिताः सन्ति अपरे आधारपुरुषाः, ते भवन्ति वर्ष्यांशः विद्वांसः। तत्र पण्डिचेरी केन्द्रीय विश्वविद्यालयात् अस्माभिः सह संयोजिताः सन्ति चक्रधर बेहरा महोदयाः। इदानीं चक्रधर बेहरा महोदयान् अहम् अनुरुन्धे, अस्माकं यः अद्य विषयः वर्तते संसदि संस्कृत विरोधी तर्कस्य प्रतिवाद, अस्मिन् विषये भवन्तः भवतां मतम् उपस्थापयन्तु।
भवतां कृते अपि 10 निमेषः समयः वर्तते। अन्तिमे वयं प्रश्नोत्तरकार्यक्रमम् उपस्थापयामः। यदि कथञ्चित् मनसि प्रश्नः अस्ति वा कोऽपि तत्र सजेशन् अस्ति अस्मिन् विषये अस्माभिः किं करणीयं तर्हि परिशेषे कार्यक्रमस्य अन्तिमे वयम् आलोचनं कुर्मः। इदानीम् अहम् अनुरुन्धे प्रोफेसर चक्रधर बेहरा महोदयान्। श्रूयते वा? श्रूयते खलु? हाँ, सत्यं। तत्र यद् सरिता महाभागा उक्तवती तत् सर्वं सत्यमेव। सर्वे एव तत्र यथा दयानिधि मारन् महोदयाः लोकसभायां यथा उक्तं तत्र तु निन्दनीय एव, निन्दां कुर्वन्ति एव सर्वे। तत्र कारणं किमर्थं? यतोहि दक्षिणभारते कापि तत्र यदा आगच्छन्ति राजनीतिः भिन्नरूपा वर्तते। दक्षिणभारते विशेषतः तमिळ्नाडु राज्ये भाषा राजनीतिः सर्वदैव प्रवर्ति वर्तते। तत्र यदा आगच्छति तदेव तत्र हिंदी भाषां प्रति तेषां महान् विरोधः दृश्यते। पुनश्च ये राजनीतिज्ञाः सन्ति तत्र हिंदी भाषा एवं संस्कृत भाषा अनयोः कः भेदः ते न जानन्ति, भेदमपि न जानन्ति। संस्कृत भाषा इत्युक्तौ हिंदी भाषा एव, हिंदी भाषा इत्युक्तौ संस्कृत भाषा एव। दक्षिण भारते यः कोऽपि गत्वा यदि हिंदी भाषायां व्यवहरति सर्वे चिन्तयन्ति एते जनाः उत्तरप्रदेशीयाः, ते आन्ध्रीयाः भवन्तु अथवा कर्णाटकीयाः भवन्तु, परन्तु सर्वे चिन्तयन्ति किम् एते सर्वे उत्तरभारतीयाः। यतोहि उत्तरभारते एव हिंदी भाषाभाषिणः जनाः सन्ति। अत्र हिंदी इत्युक्तौ सर्वे एव उत्तरभारतीयाः इति एतादृशी राजनीतिः प्रचलन् अस्ति, इदानीमपि वर्तते। तेषाम् अन्यत् किमपि तत्त्वं नास्ति। यदा इलेक्शन् आगच्छति तदानीं केवलं भाषा राजनीत्या एतावत् 30 वर्षं यावत् द्राविड मुनित्र कडगं DMK तत्र अपराजितः अभूत्। यतोहि भाषां नीत्वा जनमनसि इयं धारणा तथा परिवर्ति, तथा गाढरूपेण रहस्यरूपेण ते जनमनसि स्थापितवन्तः। यदि वयं हिंदी भाषां वदामः अथवा हिंदी राज्यं गच्छामः अथवा हिंदी भाषां कृते यदि किमपि कार्यं कुर्मः चेत् तत्र अस्माकं कलाचारः नश्यति। कलाचारः इत्युक्तौ अस्माकं यत् कल्चर् उच्यते तत्र कलाचारः तत्रापि उच्यते, संस्कृतिः तद् नूनं नश्यति। अतः अस्माभिः हिंदी भाषाया विरोधः सर्वदैव करणीयः इति न तु इदानीं यदा करुणानिधि महोदय आसन्, अन्येपि राजनीतिज्ञाः इदानीं वर्तन्ते, तेषाम् अयमेव मूलाधारः वर्तते हिंदी भाषाया विरोधः। संस्कृत भाषां प्रति तेषां विरोधः नास्ति, परन्तु किं विरोधः? तत्र संस्कृत भाषा एवं हिंदी भाषा, संस्कृत साहित्यं हिंदी साहित्यं अनयोः कः भेदः न कोऽपि जानाति। ते जानन्ति देवनागरी लिप्या संस्कृतमपि लिख्यते, पुनश्च हिंदीमपि लिख्यते। अतः संस्कृत हिंदी एव इति संस्कृत भाषा संस्कृत साहित्यं तत् सर्वं हिंदी एव इति तेषां मनसि वर्तते, ते न जानन्ति। अतः अयं विरोधः इदानीं नास्ति, बहुदिनादेव प्रचलन् अस्ति। तत्र एवं यदा भाषा आन्दोलन प्रारब्धं 64 वर्षे तमे, तत्र प्रथमतः तमिळ् जनाः तमिळ्नाडु मध्ये तस्य विरोधः प्रारब्धः। तस्मादेव कालादेव विरोधः प्रचलन् अस्ति। अस्माभिः हिंदी भाषा राष्ट्रभाषा मास्तु एवं अस्माकं देशे हिंदी भाषाया प्रचार प्रसार एतत् सर्वं मास्तु इति। इदानीं 10 वर्षात् प्रागेव किञ्चित् कुत्रापि तत्र विद्यालये
हिंदी तथा संस्कृत भाषामपि प्रारब्धं चलति एव, परन्तु इदानीमपि जनमनसि इयम् अवधारणा तथा गूढरूपेण वर्तते। यदि वयं संस्कृत तत्र हिन्दीं जानीमः, यतोहि संस्कृतभाषा हिन्दीभाषा अनयोः कोऽपि भेदः ते न जानन्ति, एतदेव प्रथमतः कारणम्। अथ किमर्थम् इत्युक्ते तत्र तेषां कलाचार अनुसारं किमपि तत्रापि कारणं विद्यते। यतोहि पुरातनकाले अलवार एवं नायनार इति सन्तः अभूत्। सन्तः अलवार ये सन्ति ते तु वैष्णवाः आसन्, रामानुजीयाः, संस्कृतानुरागिणः, संस्कृतभाषायां बहूनि तत्र काव्यशास्त्राणि भवतु, दर्शनशास्त्राणि भवतु, मन्त्राः ते रचितवन्तः। परन्तु तद् विरोधं कृत्वा संस्कृतभाषायां मास्तु तत्र अन्येपि केचन सन्तः आगच्छन्तः, ते तु भवन्ति नायनार। नायनार मध्ये प्रायशः 60 सन्तः आसन्। ते शैवाः, शाक्ताः, गणपत्याः, एते शैव मतानुलम्बिनः। ते किं कृतवन्तः, संस्कृतभाषायां लिखिताः सर्वे मन्त्राः तमिळ भाषायाम् अनुदीताः सर्वं। तस्मात् कालादेव सर्वस्मिन् देवालये यदा पूजनम् इत्यादिकं भवति अथवा विवाह इत्यादिकं भवति, तत्र संस्कृतं नैव उच्चार्यन्ते, संस्कृतमन्त्राः नैव पठ्यन्ते, संस्कृताधार मन्त्राः तत्र नैव उच्चार्यन्ते, नैव पठ्यन्ते, नैव पूज्यन्ते, न किमपि क्रियन्ते। यतोहि सर्वेषां मन्त्राणां तत्र तमिळभाषायां वर्तते, तमिळभाषायाम् अनुदिताः सन्ति। तदेव तेषां मूलाधारः। जनमनसि इयमेव इदानीं चलति। कस्मिन् मन्दिरे एवमपि तत्र कापि परम्परा दृश्यते, यदि संस्कृतभाषायां पूजनं क्रियते चेत् कस्मिन् मन्दिरे तत्र धनम् अधिकं दातव्यम्। यदि तमिळभाषायां यदि पूजनं भवति चेत् ते एव मन्त्राः, संस्कृतभाषायां लिखिताः मन्त्राः तमिळभाषायाम् अनुदिताः, यदि तानेव मन्त्रान् उच्चार्य पूजादिकं क्रियते चेत् विवाहादिकं क्रियते, तत्र धनं न्यूनं भवति। अतः तेषां तत्र कलाचारः यद् संस्कृत तमिळभाषा तत् रूढिवादिनः सन्ति, बहवः रूढिवादिनः। संस्कृतम् इत्युक्तौ एते हिन्दी जनाः। संस्कृतप्रति विरोधः नास्ति, अनयोः कः भेदः ते न किमपि जानन्ति। आओ यदि तत्र वयं किमपि वदामः चेत् श्रोतुमपि ते न इच्छन्ति, यतोहि ते सर्वे जानन्ति तत्र द्वे भाषे, संस्कृतभाषा हिन्दीभाषा उभयमपि देवनागरी लिप्यां लिखिता वर्तते। अतः एतदेव संस्कृतमपि हिन्दी एव इति अवधारणा वर्तते तेषाम्। अतः एतादृशी, परन्तु ते द्रविडाः जनाः अपि बहु विरोधिनः भवन्ति। संस्कृतस्य हिन्दीभाषायाः हिन्दीसाहित्यस्य विरोधः भवन्ति। यतोहि दीर्घदिनं 30 वर्षात् पूर्वम् अथवा 50 वर्षम् एव अभूत् भाषाराजनीतिं कृत्वा ते सर्वं तत्र जीतवन्तः। भाषाराजनीति इत्युक्तौ हिन्दीभाषायाः विरोधः, संस्कृतभाषायामपि विरोधः। संस्कृत तेषां मतानुसारं संस्कृतम् इत्युक्तौ हिन्दी एव, संस्कृतस्य प्रति विरोधः नास्ति। ते न जानन्ति किमपि अनयोः द्वयोः भाषयोः कः भेदः इति। अतः अयं विरोधः, परन्तु तेषां मनसि एते द्रविडजनाः सन्ति, ते तु संस्कृतविरोधिनः एव। यत्किमपि दयानिधि मारन् तत्र अस्माकं संसदि यत्किमपि महोदय उक्तवन्तः तत्सर्वं वयं सर्वे जानीमः, सा भाषा आगता, परन्तु तस्य विरोधः तु नूनं करणीयः। विरोधः अस्माभिः एतावत् पर्यन्तं नैव कृतम्। अहम् एकवारं तत्र यदा 64 वर्षे यदा अहं छात्रः आसम्, तदानीम् आर्के भण्डारकर दाण्डेकर महोदयः अस्माकं पाठनसमये एकवारम् उक्तवन्तः। ते कदाचित् 64 वर्षे तमे तत्र संस्कृतस्य
प्रचाराय प्रसाराय विकासाय अध्ययनार्थं किमपि अर्थयोजनं करणीयम् इति। परन्तु तदानीं सर्वकारः न कोऽपि धनं ददाति, किमपि अपि संस्कृतं प्रति धनं नासीत्। इदानीं तु अस्माकं बहवः विश्वविद्यालयाः एतत् सर्वं तत्र अध्यापकाः प्राचार्याः आचार्याः इदानीं छात्राः सन्ति, तदानीं बहु कष्टम् अभूत्। अस्माकं आचार्याः वदन्ति यत् 64 वर्षे तमे केचन पण्डिताः दक्षिणभारतीयाः तत्र महाराष्ट्रीयाः अन्ये सर्वे प्रायशः 14 पण्डिताः तदानीन्तनं शिक्षामन्त्रिणं द्रष्टुं गतवन्तः, यद् प्रार्थितवन्तः यत् संस्कृतमपि किमपि कुर्वन्तु इति। यतोहि संस्कृतस्य प्रचाराय वर्धनाय विकासाय किमपि धनं दातव्यम् अस्माकं शिक्षानीतौ। परन्तु ते खण्डितवन्तः, किमर्थं संस्कृतस्य प्रति तावत् धनं भवद्भिः अपेक्षते। अतः एका कथा आचार्याणां मुखात् मया श्रुतं, तदेव इदानीं श्रावयामि। एते सर्वे ये पण्डिताः गतवन्तः मौनं स्थित्वा मन्त्रिणां वचनं श्रुतं, सर्वे किमपि नैव उक्तवन्तः। अन्तिमे भण्डारकर महोदयः एवं उक्तवन्तः यद् मन्त्री महोदयाः अस्माकं राष्ट्रपशुः कः वर्तते? राष्ट्रपशुः व्याघ्रः। कोऽपि वनं गच्छति वा व्याघ्रं द्रष्टुं? कोऽपि व्याघ्रम् आनीय गृहे पालनं करोति वा, पालयति वा, पोषयति वा? व्याघ्रात् सर्वे बिभ्यन्ते, व्याघ्रं दृष्ट्वा मनसि भयं जायते। तदपि परन्तु सर्वकारः व्याघ्राणां अभिवृद्ध्यर्थं कियत् धनं व्ययीकरोति, किमर्थं करोति? यतोहि सः राष्ट्रपशुः वर्तते। तथैव संस्कृतभाषा अस्ति यद् भारतस्य सांस्कृतिक भाषा संस्कृति परंपरा एतत् सर्वं धारयति, भारतस्य भाषा जननी वर्तते। तस्य कृते किमपि भवद्भिः कर्तुं न शक्यते, किञ्चित् धनं भवद्भिः दातुं न शक्यते। तदानीन्तन शिक्षाशास्त्रिणः शिक्षामन्त्रिणः ज्ञातवन्तः संस्कृतस्य प्राधान्यं, तस्मादारभ्य किञ्चित् धनयोजनं धनराशि संस्कृतस्य प्रचाराय एवं चलति स्म। यथा संगीता महोदया उक्तवती यद् इदानीन्तन काले संस्कृतस्य प्रभावः शनैः शनैः न्यूनं भवति। प्रतिवर्षमेव भवन्तः पश्यन्तु, विशेषतः दक्षिणे देशे मद्रास विश्वविद्यालये कति 20 प्राध्यापकाः आसन्, इदानीं न कोऽपि वर्तते। 30 वर्षेषु न कोऽपि अस्ति, एकः एव कश्चन वर्तते। सः यदा गच्छति तदानीं विभागः शून्यमेव, तत्र बहवः शास्त्रग्रन्थाः सर्वं वर्तते, परन्तु छात्राः न सन्ति। किमर्थं? संस्कृतस्य वर्धनाय प्रचाराय अयम् अस्माकं तमिळ तत्र ये सन्ति शिक्षामन्त्रिणः ते न किमपि धनं ददति। तदेव बहु कष्टकरं दक्षिणदेशे। इदानीं किञ्चित् परिवर्तनं सञ्जातम्। अतः राजनीतिः यथा दक्षिणभारते प्रचलति सा राजनीतिः अत्र भिन्ना वर्तते। तस्य विरोधं कुर्मः, एतत्तु सत्यमेव। सः जानातु सः न जानाति अनयोः कः भेदः, किं प्राधान्यं, किमर्थम् एवं तेन उक्तं संसदि, एतत्तु सत्यं खण्डनं करणीयमेव। परन्तु तेषां मूलाधारः भिन्ना वर्तते, सर्वदैव भिन्नम् अस्ति। न तु दक्षिणभारते सहजतया अस्माभिः उच्यते, तत्र एतादृशी वार्ता यदि वयं तत्र दक्षिणभारते विशेषतः तमिळ्नाडु मध्ये वदामश्चेत् तत्र बहु विरोधः भवति। अस्माभिः एकवारं मया अहं तथा अन्ये केचन सन्ति अस्माकं संस्कृतप्रचाराय किमपि कृतवन्तः। एकस्मिन् महाविद्यालये कार्यं कृतवन्तः, 64 जनाः आगताः तत् कार्यं कर्तुं। वर्षे रात्रौ कियद् कष्टं तैः प्रदत्तं। तत्र
जनान् आहूय एते विरोधिनः अस्माकं संस्कृतिविरोधिनः कलाचारविरोधिनः वर्तन्ते। रात्रौ वयम् अस्माभिः कियत् कष्टं सोढुम् अपि तथा सामर्थ्यं नासीत्। तथा तादृशी व्यवस्था कल्पयन्ति स्म। परन्तु अतः तेषां विरोधः तु नूनं करणीयम्। संस्कृतभाषास्तु व्याघ्रसदृशः इदानीं वर्तते। यथा व्याघ्राणां राष्ट्रपक्षीणां पशूनां संरक्षणार्थं यत् किमपि धनं कियत् धनं व्ययी भवति तथैव संस्कृतभाषा वर्तते। यथा सरिता महोदया उक्तवती सर्वे एवमेव कथयन्ति, परन्तु एतावत्पर्यन्तं तस्य विरोधः नैव अभूत्। अस्माकं राष्ट्रीय संस्कृत विश्वविद्यालयस्य ये सन्ति, अन्ये यत्र यत्र वर्तन्ते तत्र कुलपतयः ते सर्वे मिलित्वा एकं पत्रं नूनं लेखनीयमासीत्। झटिति एव लेखनीयमासीत्। विरोधं कृत्वा तत्र अस्माकं संसदस्य अध्यक्षं प्रति एतद् नूनं श्रावयन्तु। परन्तु एतावत्पर्यन्तं तादृशं कार्यं नैव सम्पादितं, नैव कृतं केनापि इति मया नैव श्रुतं। तमिल्नाडु यथा मया पूर्वम् उक्तं, लोकमनसि इयं धारणा वर्तते। किं धारणा? RSS इत्युक्तौ BJP इत्युक्तौ RSS, राष्ट्रीय स्वयंसेवक संघः। इदानीमपि राष्ट्रीय स्वयंसेवकः कार्यं करोति, परन्तु तेषामपि सर्वत्र विरोधः एव भवति। यतोहि तेषां कलाचारः संस्कृति भिन्नम् इति तैः मन्यन्ते। भिन्नमस्ति। अस्माभिः द्रविडाः, द्रविडकलाचारः, द्रविडसंस्कृतिः अन्येभ्यः भिन्नं वर्तते। तद् अस्माभिः अतः अन्यस्य प्रदेशस्य राज्यस्य संस्कृतिः अस्माभिः नैव अस्माकं कृते ग्रहणीयमिति सर्वदैव तेषां दृढोक्तिः वर्तते। अतः एतदेव कार्यक्रम एतादृशं कार्यं यद् तैः कृतं दयानिधि महाराज तत्तु सर्वदैव निन्दनीयम् अस्ति। परन्तु तेषां कृते स्वरोत्तलम् अस्माभिः एतावत्पर्यन्तं नैव कृतं, नैव विहितं। तत्तु नूनं करणीयम् अस्ति। अतः यदि अनेन माध्यमेन यद् चर्चा अस्माभिः प्रारब्धा, तदनन्तरं यदि तत्र विश्वविद्यालयस्य संस्कृत विश्वविद्यालयस्य ये कुलपतयः सन्ति तैः सह सम्पर्कं यदि एकमपि पत्रं लिख्यते चेत् एतादृशं भाषणं मास्तु। यथा सरिता महोदया उक्तवती यत् तेषां यद् MP अस्ति तद् कथमपि निन्दनीयं करणीयम् अस्ति, तद् एतावत्पर्यन्तम् अस्माभिः नैव कृतं। तदर्थं प्रयासः करणीयः। अनेन माध्यमेन एव यदि केवलं वयं एतद् किं भाषणं ददामः, कर्मणि यदि शून्यं भवति चेत् अस्य न कोऽपि लाभः वर्तते। मयापि बहुवारं चेष्टितं। यदा एषा वार्ता आगता तत्र पुण्यपत्तने अथवा तद् अस्माकं तमिळ् देशे सर्वत्र इयं वार्ता प्रसारिता आसीत्। केचन विरोधिनः आगताः, केचन तत्र तेषां सहायमपि कृतवन्तः सन्ति स्म। बहुवारं दूरवाण्यां दूरदर्शने इयं वार्ता प्रसारिता, संस्कृत तत्र तमिळभाषायां प्रसारिता आसीत्, मयापि श्रुतं। परन्तु तेषां विरोधः अस्माभिः नैव कुत्रापि नैव जातः। लेखन माध्यमेन भवतु अथवा अन्यस्य केनापि माध्यमेन भवतु, एतावत्पर्यन्तं तस्य विरोधः नैव केनापि कृतः। अतः मम अयम् अभिप्रायः यद् यदि संस्कृत विश्वविद्यालयस्य कुलपतयः सर्वे मिलित्वा एकं पत्रं लिख्यते चेत् तदपि कार्यं नूनं करिष्यति। संस्कृत प्राधान्यं ददन् न्यूनम् एक पृष्ठात्मकं यदि दत्वा सर्वे हस्ताक्षरं कृत्वा तद् प्रेष्यन्ति चेत् तद् नूनं साहाय्यं करिष्यति, तेषां कृतेपि साहाय्यं भविष्यति। सोऽपि जानातु तत्र यदि एतादृशम् अहं वदामि चेत् संसदि ममापि विरोधः भवति इति सोऽपि जानातु। दयानिधि महाराज न जानाति। ते तु रूढिवादिनः, ते तु राजनीतिषु तेषाम् अन्यत्र कोऽपि तत्त्वं नास्ति। यदा प्रचारः प्रसारः भवति
तत्र केवलं भाषां गृहीत्वा तत् सर्वं कारयन्ति। भाषा इति हिंदी भाषा, अन्यत् किमपि नास्ति। परन्तु हिंदी संस्कृत अनयो भेदः ते नैव जानन्ति। अतः एवमेव प्रचलिष्यति। दयानिधि मारन् किं दयानिधिः किम् एतादृशं तत् किं संस्कृत शब्दः नासीत्, तथा वर्तते। न केवलं स्टालिन्, स्टालिन् किं भारतीय भाषा नाम वा? तेषां पितुः नाम करुणानिधिः। करुणानिधिः किं तत्र क्रिश्चियन् नाम वा? तत्तु संस्कृत नाम एव। परन्तु ते तादृशः तेषां विचारः नास्ति। विचारस्तु अत्र वर्तते, यदि वयं हिंदीं वदामः, हिंदीं स्वीकुर्मः, तदानीम् अस्माकं कलाचारः संस्कृति विनश्यति। एतादृशी धारणा न के एते जानन्ति किं प्राधान्यं, परन्तु लोकानां तत्र प्रचार समये लोकान् स्वमुखीकरणं कर्तुम् एतादृशी किं तत् प्रचारः प्रसारः क्रियते, विरोधः क्रियते। अतः ते लोकाः किं चिन्तयन्ति, ये दरिद्राः ग्रामे वसन्ति ग्रामीणाः, ओ एते तु अस्माकं कलाचारस्य संरक्षकाः वर्तन्ते, अतः तेषां कृते अस्माभिः नूनं मतदानं करणीयम्। अन्यत् किमपि भवतु वा न भवतु, परन्तु अस्माकं संस्कृतेः कलाचारस्य संरक्षकाः एते सन्ति इति हेतोः जनाः मतदानं कुर्वन्ति तेषां पक्षे। अन्यत् किमपि नास्ति, जनाः अपि न जानन्ति। इदानीं यतोहि तत्र इदानीं न्यूनतया चलति। शनैः जनाः इदानीम् अवबुद्धाः तत्र संस्कृतस्य किं प्राधान्यं, परन्तु एतत् चलति एव। तत्र अहं तु दक्षिणभारते तिष्ठामि, अहं जानामि अत्र किं किं प्रचलति। एकस्मिन् दिने अस्माभिः तत्र अस्माकं एतत् किं राष्ट्रीयसंस्कृत विश्वविद्यालयः अस्ति खलु, अन्तः कोऽपि न आगच्छति, परन्तु तत्र द्रविडीयः DMK द्रविडमुनित्रकळगम् अस्य ये सन्ति समर्थकाः, यत्किमपि हिंदी कार्यक्रमं भवतु संस्कृतं कार्यक्रमं भवतु, ते नूनं प्रतिवादं कुर्वन्ति, प्रतिदिनं कुर्वन्ति। अहं न केवलं तत्र संस्कृतस्य अध्यापकः आचार्यः अस्मि, परन्तु तत्र अस्माकं यद् अफिशियल् लाङ्ग्वेज् वर्तते खलु, तस्यापि अहं किञ्चित् कार्यं करोमि। यदा कदाचित् करोमि, तस्य विरोधः भवति, नूनं पत्रिकासु आगच्छति, परन्तु मम भीतिः नास्ति। अहं तु तत् साक्षात् गवर्नर् महोदयं राज्यपाल महोदयं विनिमये एतत् ऑफिशियल लैंग्वेज कार्यक्रमः वर्तते, भवन्तः नूनम् आगमिष्यन्ति, यदा ते आगच्छन्ति न कोऽपि तस्य विरोधः भवति। परन्तु एतादृशी भाषा समस्या, एतादृशी भिन्ना धारणा संस्कृतं प्रति इदानीं लोकानां मनसि वर्तते। अतः तस्य खण्डनम् अस्माभिः दृढवाक्येन करणीयं, कथमपि करणीयम्। एतावत् नैव कृतं भवतु नाम अहं पुनः यतोहि अहं तु इदानीं बहिः अस्मि। यदा प्रातः ह्यः सायङ्काले बुद्धेश्वर महोदयैः उक्तं भवन्तः अपि पञ्चनिमेषम् अथवा 10 निमेषं यावत् किमपि वक्तव्यं मया उक्तं भवतु, अहं तु तस्मिन् समये मार्गे भवामि, भवतु नूनं किञ्चित् तत्र भवताम् आज्ञां नूनम् अहं परिपालयामि। संक्षिप्तरूपेण किञ्चित् भवतां सविधौ उपस्थापितं मया। धन्यवादः। अस्तु, धन्यवादाः महोदयाः। भवन्तः भवताम् अभिमतं सम्यक्तया अत्र उपस्थापितवन्तः। सर्वेषु स्तरेषु ये तावत् संस्कृतं विरोधीकृत्य कथां कथयन्ति उपस्थापयन्ति, तेषां समेषां वयं विरोधं कुर्मः। न्यूनातिन्यूनं लिखितरूपेण यदि वयं तत्र संसदि वा लोकसभायाः अध्यक्षाणां कृते यदि वयं प्रेषयामः, मन्ये अयं विरोधः समीचीनः भविष्यति इति बेहरा महोदयानाम् आशयः आसीत्। अपि च ये खलु अधमाः न जानन्ति हिंदी संस्कृतयोर्मध्ये कः भेदः, ते तु विरोधं करिष्यन्ति इत्यत्र नास्ति सन्देहस्य लेशः। तर्हि अस्माकं कर्तव्यं भवति सर्वेषु स्तरेषु अस्य प्रतिवादस्य तस्य दया तत्र मारन् महोदयस्य तत्र विरोधं वयं यथा सर्वे कर्तुं पारयामः,
लिखितरूपेण भवतु अथवा आलोचना माध्यमेन भवतु संगोष्ठी आयोजनेन भवतु अवश्यमेव वयं सर्वे मिलित्वा तस्य विरोधं कुर्मः। अन्यथा किं भवति, अस्माकं यः परिचयः, वयं सर्वे संस्कृतज्ञाः संस्कृतमातुः सेवकाः, ते अधमा न जानन्ति। यदि अस्माकं माता वयस्का भवति वा असुस्था भवति, किं तस्य शुश्रूषार्थं वयम् अर्थव्ययं न करिष्यामः? यतोहि वयं सर्वे जानीमः संस्कृतभाषा भवति सर्वासां भाषाणां जननी। तर्हि संस्कृतभाषायाः कृते, संस्कृतभाषायाः संरक्षणार्थं वा संसदि किं किं भवति तत्सर्वं विवरणं वयं संस्कृतेन कथं पठितुं न पारयामः? एतदर्थं ते प्रतिवादं कुर्वन्ति। अत्र अर्थस्य अपचयो भवति। अस्य मतस्य वयं पूर्णरूपेण विरोधं कुर्मः इति हेतोः बेहरा महोदयानां यः अत्र अभिमतं वा यत् अभिमतम् अस्ति, लिखितरूपेण यदि वयं संसदः सभापतीनां वयं यदि प्रेरयामः, मन्ये अस्माकं अस्मिन् विषये तत्र विरोधप्रदर्शनं भविष्यति इत्यत्र नास्ति सन्देहस्य लेशः। अस्तु, बेहरा महोदयानां कृते अहं व्यासश्री परिवारपक्षतः साधुवादं कृतज्ञतां विनिवेदयामि। अस्तु, इदानीम् अस्माभिः सह अपरे ये संस्कृतसेवकाः, संस्कृतस्य कृते दत्तप्राणाः सन्ति, तत्र केन्द्रीय संस्कृत विश्वविद्यालयात् सदाशिवपरिसरात् अस्माभिः सह संयोजिताः सन्ति सुशान्तकुमार राजमहोदयः। इदानीं राजमहोदयः अनुरुध्यन्ते अस्मिन् प्रसङ्गे भवन्तः भवताम् अभिमतम् उपस्थापयन्तु इति। प्रोफेसर सुशान्तकुमार राजमहोदय। नमो नमः। हिमालयात् कुमारिकां कचुम्बितं सुविस्तृतं विचित्ररत्नगर्भितं महासमुद्ररञ्जितं समग्रभूमिमण्डलं विमण्डलेन मण्डितं प्रभाकर प्रभारतं सदैव भाति भारतं प्रभाकर प्रभारतं सदैव भाति भारतम्। मन्याः महर्षि व्यासदेव राष्ट्रीय प्राच्य विद्या गवेषणा केन्द्रस्य सर्वे सदस्याः भारतवर्षस्य विविध देशेभ्यः संयोजिताः विद्वांसः सर्वोपरि वर्तन्ते सभापतयः अस्मद्गुरवः आचार्य शतपथी महोदयाः, अस्मद्गुरवः आचार्य प्रमोद मिश्र महोदयाः, आचार्याः अस्मज्येष्ठाः बुद्धेश्वर सारंगी महोदयाः, आचार्याः चक्रधर बेहरा महोदयाः अस्मज्येष्ठाः, अपरे च सर्वे वक्तारः संयोजकाः प्रशांत कुमार मोहना महोदयाः समादिष्टोऽस्मि। अद्य संसदि संस्कृत विरोधी तर्कस्य प्रतिपादाय संवादगोष्ठी। वस्तुतः अस्य प्रसंगस्य उपरि अत्यंत महत्वपूर्ण भाषणद्वयं मया श्रुतम्। अहं तु चिन्तितवान् यदा निर्देशः आगतः किं वक्तव्यम् इति, परन्तु बहु चर्चा जाता। वास्तवतः डीएमके इत्यस्य यः संसदः श्री दयानिधि महोदयः यत् विरोधं कृतवन्तः,
सर्वे वदन्ति दयानिधि इति संस्कृत शब्द तत्र चिंता नास्ति, सर्वेषां तत्र विरोधः नास्ति, परन्तु तेन सह तस्य कौलिकरीति वर्तते मारनीति। अतः तत्कर्म तु करिष्यति यद्वा भवतु। किमपि महत्त्वं न स्थास्यति। अद्यत्वे पश्यामः चेत् एन्डीपी भवतु वा सर्वकारस्य गतिविधिः भवतु वा विश्वविद्यालय गतिविधिः भवतु, पूर्वापेक्षया इदानीं संस्कृतस्य एव प्रचार प्रसार अधिक यथा भविष्यति तन्निमित्तं चेष्टा भवति। तथापि केचन तस्य विरोधं कृतवन्तः करिष्यन्ति। तत्र येषां यादृश संस्कारानुरूपं कार्यमेव करिष्यन्ति। प्राचीन किमपि एकं पद्यं मया स्मर्यते यत् या भाषा नितरां ददाति सुकृतं या भारती भारते या भाषा जननी सदा गुणमयी या लोक भाषा स्वतः भाषान्ताम जनता त्यजन्ति नितरां पाश्चात्य भाषा प्रिया तम वार्तां मदिका मोहो विगृणुम हा भारते संस्कृति हा भारते संस्कृति। अतः भाषान्तः जनाः तस्य विरोधं करिष्यन्ति। तत्र किमाश्चर्यम्? परन्तु इतः पूर्वम् अस्मत् ज्येष्ठाः चक्रधर आचार्य चक्रधर बेहरा महोदयाः उक्तवन्तः यत् एतस्य विरोधः कर्तव्यः पुनः कुत्र वाचस्पतये सविदे। पश्यन्तु, एतस्य विरोधात् पूर्वं वाचस्पति महोदयाः ओम बिरला महोदयाः झटिति एव विरोधं कृतवन्तः। ते तत् संस्कृतया सह षड्भाषाणां कृते तत्र कथं अनुवाद प्रक्रिया द्रुततरा भविष्यति तन्निमित्तं नियम प्रणयनमपि कृतवन्तः। अतः तत्र केवलं 10 भाषासु अनुवाद प्रक्रिया आसीत्। इदानीं 6 भाषाः तत्र योजिताः। तेन 16 भविष्यति, तदेव तत्र चिन्तनस्य विषयः नास्ति। परन्तु इदानीम् अस्माकं चिन्तनस्य विषयः भवति अस्माकं संस्कृत भाषा, संस्कृत शास्त्रं, संस्कृत साहित्यं कति जनाः पठन्ति, कति जनाः संस्कृत युक्ताः भवन्ति, तत्र कति जनाः संस्कृत निष्ठाः भवन्ति, तदेव चिन्तनस्य विषयः। यदि तत्र विरोधः कदाचित् साक्षात् विरोधः भवति, कदाचित् परंपरया विरोधः भवति। यदि वयम् अस्माकं ये संस्कृत जनाः समग्र भारते, न केवलं भारते, समग्र विश्वे ये संस्कृत जनाः भवन्ति, ते संस्कृत जनाः केवलं तस्य संस्कृतस्य प्रचार प्रसार तस्य संस्कृतस्य कृते दत्तप्राणाः भविष्यन्ति, तर्हि एतादृशी समस्या न भविष्यति। इदानीं तत्र मैडम उक्तवती यत् स्वल्पसंख्यकाः जनाः ये वर्तन्ते ततोपि अधिक जनाः संस्कृतं वदन्ति। तत्र यदि इतोपि संस्कृत किमर्थम् इत्युक्ते सर्वे वयं जानीमहे
यत् भारतवर्षे भारतवर्षं यदि प्राचीने काले विश्वगुरु आसीत् पुरा समस्तं जगत् व्यभासयत प्रदानतः ज्ञान महामनेरणम् अशिक्षय जीवन पर्व सर्वरि विभेदिनं य प्रथमे ऋणोदये भारतवर्षस्य सृष्टेः प्रारम्भे एव भारतवर्षमासीत् न केवलं समग्र विश्वस्य गुरु आसीत् तत्र कारणं केवलं संस्कृतं संस्कृतशास्त्रं संस्कृत ज्ञान परंपरा इदानीं नूतन प्राचीन ज्ञान परंपरायाः विकास निमित्तं सर्वकारः सततचेष्टितः अस्ति ज्ञान परंपरायाः प्रचार प्रसार निमित्तं सततचेष्टितः अस्ति अतः अयमेव सुवर्ण समयः अयमेव अस्मिन्नेव समये संस्कृतस्य रक्षा निमित्तं किं कृतं मार्च 2020 मध्ये यत् विश्वविद्यालय त्रयं तत्र डीम्ड यूनिवर्सिटी इति आसीत् मानित विश्वविद्यालय तत्र त्रयं विश्वविद्यालय त्रयं तत्र संपूर्ण केंद्रीय विश्वविद्यालय रूपेण स्थापित संसदेन स्थापित संसदीय स्थापित सर्वकारेण स्थापित पुनश्च भवन्तः जानन्तु अस्माकं त्रिषु विश्वविद्यालयेषु अस्माकं केंद्रीय संस्कृत विश्वविद्यालये पुनश्च श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालये पुनश्च राष्ट्रीय संस्कृत विश्वविद्यालय तिरुपतौ तत्र अस्माकं विद्यायाः प्रचार प्रसार निमित्तम् अत्र संस्कृत वाङ्मये कथं विज्ञानं वर्तते कथं गणितशास्त्रं वर्तते कथं ज्योतिषशास्त्रं वर्तते कथं विधिशास्त्रं वर्तते कथं आयुर्वेदः वर्तते तन्निमित्तम् एक विभागः तत्र परिकल्पितः अस्ति इदानीं विधिशास्त्रम् अस्माकं केन्द्रीय विश्वविद्यालयेन संयोजितम् अस्ति तत्र आयुर्विज्ञानस्य अपि संयोजनं जातं वेदस्य प्रचार प्रसार निमित्तं प्रबलचेष्टा जायते तर्हि एवं यदि प्रचेष्टा वयं करिष्यामः तर्हि 5 वर्षाभ्यन्तरमेव संस्कृतस्य उन्नति तादृशी भविष्यति यत्र विरोधः न कदापि विरोधस्य शङ्कापि न भविष्यति यदा तदानीं सर्वे एव चिन्तयिष्यन्ति यदि पठनीयं केवलं संस्कृतं पठनीयं यदि विज्ञानं वर्तते संस्कृते वर्तते यदि चिकित्सा विज्ञानं वर्तते संस्कृते वर्तते यदि विधि विज्ञानं वा विधिज्ञानं वा तद्वर्तते संस्कृते वर्तते तर्हि अस्माकं संस्कृत विश्वविद्यालय केन्द्रीय संस्कृत विश्वविद्यालय सर्वविधं प्रयत्नं करोति अस्माकं कुलपतयः ये श्रीनिवास वरखडी महोदयाः ते इदानीं सतत प्रयत्नशीलाः सन्ति ते एतस्य विरोधं न कृतवन्तः इति वयं न चिन्तयामः ते कृतवन्तः एव बुद्धेश्वर षडङ्गी महोदयाः सम्यक् जानन्ति झटिति एव तत्र दत्तमेव पत्र तन्निमित्तं ततोपि आश्वासनम् आगतम् अतः वरखडी महोदयाः अस्माकं कुलपतयः प्रयत्नशीलाः भवन्ति यावत् पर्यन्तम् अस्माकं केन्द्रीय संस्कृत विश्वविद्यालयस्य स्थानं भारतवर्षे सर्वोपरि न भविष्यति भारतवर्षे ये विषयाः वर्तन्ते अन्येषु विश्वविद्यालयेषु ते सर्वेव विषयाः अत्र संयोजिताः भविष्यन्ति नूतन शिक्षा नीति आगता झटिति एव अस्माकं विश्वविद्यालय सर्वप्रथमे तद् संयोजिता अतः वयं प्रयत्नशीलाः भवेम तेन सह अस्माभिः सह यदि भारत अध्यापकाः सर्वे यदि अस्माभिः सह स्थास्यन्ति तर्हि चिन्ता नास्ति अवश्यं मम
अस्मिन् प्रसंगे ये विरोधं कृतवन्तः ये सांसदाः ये सर्वकारीयाः कर्मचारिणः ते तु विरोधं कुर्वन्ति परन्तु सदा क्रान्तः कालः कलयति कलाकर्मकुशलं तत्र मम राष्ट्रं रक्षति रक्षितम् इति नाटकतः एकं पद्यं मनसि आरक्षण बलम तदा क्रांतः सर्वे भवति जनता भाग्य विफला न मित्रं पुत्रो वा प्रभवति विकर्मान्त समये सदा क्रांतः कालः कलयति कला कर्म कुफल सदा आक्रांतः कालः समय आकलयति एतेषां दुष्ट चरित्र संपन्नानां जनानां कलाकर्मणः कुफलं किं भवति तत् ते चिन्तयन्ति कालः चिन्तयति यदा कश्चित् धूर्तः यद् चक्रधर महोदयः उक्तवन्तः तश्चित् धूर्तः केनापि प्रकारेण धरारक्षण बलं निवहति तदा सर्वे जनाः आक्रान्ताः भवन्ति इत्यत्र नास्ति कठिनता स्वभाव एव ते करिष्यन्ति अतः यदा कश्चित् धूर्तः निवहति धरारक्षण बलं तदा क्रान्ताः सर्वे भवति जनता भाग्य विफला यथा वयं संस्कृतज्ञाः चिन्तयामः वयं भाग्य विफलाः अस्माकं विषये समर्थनं नास्ति एते विरोधं कृतवन्तः भवतु नाम समय तस्य वर्तते तस्य तु समय नास्ति असमये केवलं प्रलापं करोति अतः तदानीं न मित्रं पुत्रो वा प्रभवति विकर्मान्त समये अकर्म समये न कोऽपि प्रभवति न कोऽपि प्रभावयितुं समर्थो भवति परन्तु सदा कालः समयः सदा क्रान्तः कालः कलयति आकलयति कलाकर्म अतः इत्यत्र सन्देहस्य अवकाशः नास्ति केवलं वयं कर्तव्यं केवलं कुर्मः वयम् अस्माकं यत् कर्तव्यं संस्कृतस्य कृते अस्माभिः तत्र परिचिताः भवेम संस्कृतस्य कृते धन उपार्जनं कुर्मः संस्कृतस्य कृते परिवार प्रतिपोषणं कुर्मः अतः इदानीं संस्कृतस्य कृते किमपि कार्यम् अस्माभिः साधनीयम् तस्य प्रचार प्रसार अस्माकमेव दायित्वं ते तु न जानन्ति संस्कृतस्य महत्त्वं ते किं वदिष्यन्ति यथा तेषां ज्ञानं भविष्यति तथैव प्रयत्नशीलाः भविष्यामः तत्र एतादृश कर्मणि एते उद्देश्य स्वयं महोदया अत्यन्त प्रयत्नशीलाः वर्तन्ते तैः सह अस्माकं गुरवः वर्तन्ते पुनश्च अस्माकम् अनुजाः प्रशांत कुमारः अपि वर्तन्ते अतः वयं निश्चितं नूनं सफला भविष्यामः अतः एतेषां सर्वेषां लक्ष्यं पूर्णं भवतु वयं सफला भवेम इत्यत्र चिन्ता नास्ति नादिकं वदामि सर्वेषां मङ्गलं भवतु संस्कृतस्य रक्षा भवतु संस्कृतस्य प्रचार प्रसार भवतु संस्कृत भाषा बलेन समग्र भारतवर्षं विश्वस्य गुरु भवतु इति उक्त्वा विरमामि विस्तरात् जयतु भारतं जयतु संस्कृतं नमो नमः। धन्यवादाः आचार्याः भवन्तः भवताम् अभिमतम् अत्र सम्यक् उपस्थापितवन्तः यदि बलिष्ठ प्रतिपक्षिः न स्यात् तर्हि युद्धकरणस्य को लाभः तर्हि वयं कर्तव्येन यदि वयं सर्वे संस्कृतज्ञाः अस्माकं स्वकर्तव्यं सम्यक् रूपेण परिपालयामः तर्हि ये तावत् संस्कृतं विरोधं कुर्वन्ति तेषां कृते अस्माकं कर्तव्यपालनम् एव विरोधः प्रदर्शनं भविष्यति इति भवतां कथनस्य आशयः आसीत् अस्तु इति हेतोः अत्र वयं सर्वे संस्कृतज्ञाः संस्कृत मातुः सेवकाः संस्कृतस्य कथं रक्षणं भविष्यति इति हेतोः वयं सर्वे प्रयत्नशीलाः भविष्यामः इत्यत्र नास्ति सन्देहस्य लेशः तर्हि इदानीं व्यासश्री परिवारपक्षतः भवतां कृते अहं साधुवादं विनिवेद्य अग्रे गच्छामः। इदानीम् अस्माभिः सह संयोजिताः सन्ति तत्र
विश्वभारती विश्वविद्यालयात् वेदविभागीयः आचार्यः प्रोफेसर निरञ्जन जेना महोदयः इदानीम् आचार्यः अनुरुध्यन्ते संसदि संस्कृतं विरुध्य जे तावत् तत्र डीएमके एमपी महोदयः अत्र यद् मतम् उपस्थापितं भवन्तः सर्वे श्रुतवन्तः। अस्मिन् विषये अस्माकं कर्तव्यं किं वयं केवलं जे तावत् विरोधं कुर्वन्ति तेषां वचनं शृणुमः एवं प्रकारेण श्रुत्वा स्थिरो भविष्यामः अथवा अस्माकं किमपि अत्र कर्तव्यं वर्तते तस्य प्रतिवादः अस्माभिः करणीयः। अस्मिन् विषये भवताम् अभिमतं भवन्तः उपस्थापयन्तु इति आचार्यः। ॐ यस्य निश्वसितं वेदाः यो वेदेभ्यखिलं जगत् निर्ममे तमहं वन्दे विद्यातीर्थमहेश्वरम्। व्यासश्री ज्ञानपीठ विचार विमर्शः पक्षतः अन्तर्जाल माध्यमेन समायोजिताः यं संगोष्ठ्यां व्यास परिवारस्य सर्वे सदस्याः अन्ये अपि विद्वांसः संस्कृत प्रेमिणः संस्कृतानुरागिणः संस्कृत भाषायाः रक्षकाः सेवकाः पालकाः कुशकाः जे विराजन्ते भवतीनां सर्वेषां सर्वासां मतिमतां श्रीमताम् अभिवाद्य स्वागतीकृत्य च समासेन किंचित वच्मि। मम तर्कस्य विमर्शः इत्यस्मिन् प्रसंगे जा समस्या परिलक्ष्यते अस्याः समस्यायाः निराकरणं समाधानं कथं करणीयम् अलं विस्तरेण। परन्तु यदि वयं पश्यामः मनुष्य जीवनस्य जन्मतः आजन्मतः अंत्येष्टिक्रिया जावत् जहाँ विधयः संपाद्यते ताः सर्वे वैदिक शास्त्र द्वारा परिपाल्यते अनुपाल्यते। अस्तु तावत् अस्माकं भारतीय परंपरायाः संस्कृत्याः वैदिक संस्कृत्याः सनातन संस्कृत्याः सर्वत्र सर्वथा सर्वदा प्रसंगता दरीदृश्यते। वैदिक कालात् आरभ्य साम्प्रतिक कालपर्यन्तम् इदानीम् अपि तत्र यदि वयं पश्यामः वेदस्य लक्षण विषये आदौ यदि चर्चा कुर्मः तर्हि इष्ट प्राप्त्यनिष्ट परिहारयुः अलौकिकम् उपायं जो वेदयति स वेदः। अस्तु इष्ट प्राप्तिः। अतः इष्ट प्राप्तेः उपायः मार्गः यत्र वर्तते तत्र वैदिक शास्त्रे वेदे अपि वर्तते। यदि वयं पश्यामः तत्र वेदस्य मनुना अपि तत्र यथार्थेन उक्तं वेदोखिल धर्ममूलं स्मृति सीते च तद्विदाम् आचारस्यैव साधूनाम् आत्मनस्तुष्टिरेव च। अयं तत्र विचारः सर्वत्र मनुष्य जीवनस्य चतुर्वर्ग फलप्राप्ति निमित्तम् आदिभौतिक आदिदैविक आध्यात्मिक चतुर्वर्ग फलप्राप्ति निमित्तं यत्र विचारः वर्तते मनुष्य जीवनस्य परिपूर्णता प्राप्ति अर्थं यत्र यस्मिन् शास्त्रे जः विचारः वर्तते उपाय वर्तते तत्र संस्कृत साहित्य एव वर्तते। परन्तु जे निन्दकाः अस्या सभ्यतायाः सनातनी सभ्यतायाः भारतीय परंपरायाः जे निन्दकाः सन्ति ते कदापि संस्कृतस्य
तत्व तात्विक मर्म ज्ञानम न जानन्ति। यदि यस्मिन् विषये ज्ञानम न वर्तते तस्मिन् विषये तस्य मतामतं तर्कः तत्र कथं भविष्यति। अतः मम पूर्वसुरैः पूर्व वक्तृपादैः जा समस्यायाः समाधानं तत्र सर्वकार द्वारा कथं अस्माभिः सर्वे मिलित्वा कथं तत्र निवेदनं करिष्यामः एतस्मिन् विषये सर्वे सम्यक्तया उक्तम्। अत्र मम वक्तव्यम् अत्र न वर्तते। बहु कालात् आरभ्य तत्र चतुर्वादतः इदानीं प्रचलति। तत्र सर्वे एका कथा तत्र सर्वेषां विचारः मतामतः तत्र एकमेव। अतः अत्र मम वक्तव्यं तत्र अधिकं न वर्तते। तर्हि अस्या समस्यायाः समाधानं कथं भविष्यति सर्वे मिलित्वा यदि प्रयत्नं करिष्यामः तर्हि सम्यक् भविष्यति इति उक्त्वा समासेन अत्यल्पेन अहं विरमामि। सर्वेषां कृते धन्यवादः। नमो नमः। धन्यवादाः आचार्याः। भवन्तः भवताम् अभिमतम् अत्र उपस्थापितवन्तः। वयं सर्वे मिलित्वा यदि सर्वकारस्य समीपे अस्य प्रतिवादं कुर्मः, अस्मिन् विषये प्रतिवादं कुर्मः, तर्हि ये तावत् संस्कृतनिन्दकाः सन्ति, संस्कृतस्य वैशिष्ट्यं, संस्कृतस्य महत्त्वं, संस्कृतभाषायाः महनीयतां ये सर्वे न जानन्ति तेषां कृते भविष्यति अस्माकं महान् विरोधप्रदर्शनम्। अस्तु, तर्हि भवतां कृते अहं व्यासश्रीपरिवारपक्षतः साधुवादं कृतज्ञतां विनिवेदयामि। भवन्तः भवतां मतम् अत्र उपस्थापितवन्तः। इतः पूर्वम् अस्माभिः श्रुतं सरिता शर्मा महोदयाभिः यद् प्रतिपादितं तत्र दयानिधि मारन् इत्यस्य कृते किमपि कर्तव्यं भविष्यति तर्हि वयं सर्वे मिलित्वा लिखिताकारेण यदि वयं लोकसभायाः अध्यक्षाणां कृते वयं प्रेषयामः, अयानां यद् अभिमतमासीत् वयं सर्वे मिलित्वा ये सर्वे संस्कृत विश्वविद्यालयस्य कुलपतयः सन्ति, ये सर्वे संस्कृत अनुरागिणः सन्ति, संस्कृतं पठन्ति, ते यदि लिखितरूपेण तत्र प्रेषयामः लोकसभायाः अध्यक्षं प्रति, पुनश्च अपर कोऽपि यदि कश्चन उपायः वर्तते तर्हि अत्र वयम् आलोचयामः। एवं प्रकारेण अत्र सर्वे तेषां मतम् अत्र उपस्थापितवन्तः। इदानीम् अत्र बहवः विद्वांसः अत्र संयोजिताः सन्ति। ते यदि इच्छन्ति तेषाम् अभिमतम् उपस्थापयितुम् इदानीं ते कथयितुं पारयिष्यन्ति। अत्र यथा अस्माकं कुलदीप कुमार महोदयाः सन्ति, तत्र बहवः विद्वांसः अत्र संयोजिताः सन्ति, संस्कृतज्ञाः सन्ति, सुनील देई महोदयाः सन्ति, अस्माकं समन्वयिका महोदया तु कथयिष्यन्ति कथं वयम् अस्याः कथायाः विरोधं कुर्मः। यदि अपरे कोऽपि अत्र इच्छन्ति अस्मिन् विषये मतम् उपस्थापयितुं तर्हि इदानीं ते उपस्थापयिष्यन्ति अस्मिन् विषये। सरिता महोदयाः उक्तवत्यः वा? आमाम्। अच्छा, तत्र इंदिरा कृष्णकुमार किमपि वक्तुम् इच्छति? Yes, I would like to speak this in English because I will not be able to express myself very fluently in Sanskrit. Sir, there was a mention about the hatred for Devanagari. Yes. Actually, DMK as a party is an offshoot of Dravida Kazhagam, which perhaps was founded as early as 1921. And one E.V. Ramaswamy Naikar was the leader of that Dravida Kazhagam. They had a deep-rooted hatred for Brahminical culture. They felt
that if Brahminical culture has to be liquidated, first attack Sanskrit. And because they didn't, they had so much of hatred for Sanskrit in this manner, they also wanted to liquidate, they wanted to flush out Devanagari from their activities and from their arena of life. And because of that, they had a hatred for Hindi also, because Hindi also has Devanagari. Another reason is, so this actually started as a hatred for a particular group in the society. Another thing, later, when Hindi was made the official language, the fear was that if Hindi is the official language in exams like UPSC exams, South Indians will be having a handicap. But actually, they don't understand that India is one. Say to Himachalam, from the Himalayas to the ocean, it's one land. Ganga and other concepts are there. These things have been completely forgotten by Dravida Kazhagam and then their successors, DMK. On the other hand, what we have to take care is the Sanskrit knowing people, Sanskrit teachers, Sanskrit pundits, on the other hand, have to show a lot of liberal-mindedness, large-heartedness, to absorb the fact that India is one, whether attitude has to come from the Sanskrit scholars also, sir. So I feel there is much can be done if there is an emotional integration. Thank you, sir. Yes, madam. Very good. Whatever it may be, they should know that Panini is not South Indian or not North Indian. He is Indian. Kapila is Indian. Shankaracharya is Indian. Not South Indian or not Indian. But it is matter of regret that such type of manner now elected as MP in our India. The persons who have no knowledge regarding the Indian culture and Indian heritage. And other thing, on the other hand, we the Sanskrit people haven't any power or any propagation on any such type of scientific activities to create heartbeat regarding the Sanskrit in all over India's people. If all citizens will feel that this is my language, all Indian languages are created from only Sanskrit, so such type of version should not be placed in parliament. And also, other thing you see, that is our duty. If one MP is taking his oath in Sanskrit, that means the total people of that area are they are supporting the Sanskrit. So in assembly, in parliament, there are numbers of MPs and MLAs are taking oath in Sanskrit. So such type of scientific causes, social causes should be created by all Sanskrit scholars now. We have to create heartbeat of all Indians that it is our mother language. This language can drive us up to Vishwaguru. No other language can drive it. And on the other thing, now Vivekananda is worshipped all over India, all over world, due to the Upanishadic knowledge. And the Upanishadic knowledge is total the knowledge of all of our India. Okay, very good suggestion. Thank you, madam. Yes, Prashanta, please continue. Thank you, sir. Thank you, sir. Well said. I am a votary of Sanskrit. To my last breath, I will bat for Sanskrit. I was just pointing out another possible viewpoint. Thank you, sir. Well accepted. Your point have been well accepted. No. Thank you, sir. You told actually true fact. Why the Dravidians are always saying or always speaking against the Sanskrit or Hindi.
They think that if Sanskrit or Hindi will come, then the Dravidian, the South Indian people will be handicapped. But this is not. They should think that Sanskrit is our rich language, rich culture. Panini is there. We haven't any text like Panini, which guides the total entire world in literature and grammar. Very good, very good, very good. Nice. Welcome, madam. Yes, Prashant. अस्तु अस्तु अत्र अन्ये जे अत्र संयोजिताः सन्ति संस्कृतविद्वांसः वा संस्कृतानुरागिणः जे अत्र उपस्थिताः सन्ति तेषां यदि किमपि अभिमतं वर्तते अस्मिन् विषये ते अत्र उपस्थापयिष्यन्ति अन्यथा वयम् अग्रे गच्छामः। अस्तु तर्हि इदानीम् अहम् अनुरुन्धे अस्माकं समन्वयकमहोदयान् तेषां किमपि यदि वक्तव्यम् अस्ति तर्हि ते अत्र कृपया उपस्थापयन्तु। बहु धन्यवादाः अस्माकं प्रशान्तकुमार महला महोदयः। वस्तुतः अत्र बिन्दुद्वयम् अस्माभिः एव उपस्थापितम्। प्रथमबिन्दुः भवति यत् संस्कृतस्य अवमानं नाम राष्ट्रस्य अवमानम् इति वयं संस्कृतज्ञाः जानीमः, किन्तु भारतीयाः इदानीं यावत् तथा न चिन्तयन्ति। एतदर्थं यदा एतादृशः जनः पार्लियामेंट् मध्ये वदति तदा तु अन्यजनाः प्रतिवादं न कुर्वन्ति, केवलमेव वाचस्पति महोदयाः एव प्रतिवादं कृतवन्तः। तदा तु झटित्येव सर्वे तस्य प्रतिवादं कृतवन्तः स्यात् तर्हि अवश्यमेव कदाचित् वयं जानीमः यत् संस्कृतस्य कृते तेषां तु मनसि कापि प्रीतिः अस्ति। अतएव तत्र अस्माकमपि बहु कार्यमस्ति। संस्कृतभाषायाः या वैज्ञानिकता वर्तते तां वैज्ञानिकताम् आनीय समाजे कोणे कोणे एव स्थापनीयं। यत् भवन्तः पश्यन्तु इयं भाषा दैवी भाषा कर्मकाण्डादिकं दैवी भाषायां चलति, अत्रापि विज्ञानमस्ति, आयुर्वेदः अस्ति, योगः अस्ति। पश्यन्तु एकमेव एव संस्कृतभाषया रचिताः ग्रन्थाः आयुर्वेदग्रन्थाः योगग्रन्थाः। इदानीं बाबा रामदेव महोदयः तानेव नीत्वा सम्पूर्ण विश्वे कोटिपरिमितमर्थम् उपार्जयत्। विवेकानंद महोदय तत्र गतवन्तः, केवलमेव संस्कृतस्य उपनिषद्वाक्यम् उक्त्वा एव भारतस्य गौरवं वर्तते। एतादृशं चिन्तनम् इदानीं तु अपेक्षते। कुत्र? प्राथमिक विद्यालये प्राथमिक स्तरे यदि शिशोः मनसि एतादृशी चिन्ता आगमिष्यति तर्हि प्रायशः परवर्तिनि पर्याये एतादृशी अवस्था न स्यात्। वयं सर्वे जानीमः, तथापि तस्य एव पूर्णतया प्रीतिपूर्वकं प्रचारः न भवति। वयं जे वृत्तिधारिणः अस्माकं तत् कर्तव्यमस्ति। अस्तु, आगामिनि भानुवासरे तु एकस्य विशिष्ट विषयस्य पर्यालोचना बनारस हिंदू विश्वविद्यालय। अद्य ये अस्माकं प्रार्थनाम् अङ्गीकृत्य आगतवन्तः ते सर्वे व्यासश्री परिवारस्य सदस्याः। एतदर्थं भवन्तः भवत्यः आङ्ग्लो भाषया न्यूस् पेपर् आगच्छति, हिंदी भाषया आगच्छति, तत्रैव लिखित्वा प्रयच्छन्तु। व्यासश्री पक्षतः दयानिधि महाराज महोदयानां वक्तव्यस्य उपरि प्रतिवादत सभा आगता। संक्षिप्त न्यूज कृत्वा तदेव आनयन्तु। अस्माकं वस्तु वार्कडी महोदयः एव बहु कार्यं कुर्वन्ति, तेन माध्यमेन वयं तावत् पार्लियामेंट् मध्ये अपि तत् स्थापयामः। अस्तु तर्हि इदानीम् अन्तिमसमयः समागतः। धन्यवादार्थमेव धन्यवादं किम् अस्माकं तु शान्तिमन्त्रनिमित्तम् अहम् अनुरुद्धे उमाकन्द पण्डा महोदयाः एव मन्त्रम् उपस्थापयन्ति। मन्ये पण्डा महोदयाः न सन्ति इति हेतोः अस्माकं गतिकृष्ण अस्ति महोदय। सरिता मैडम वेलकम। अस्तु गतिकृष्ण अग्रे सारयतु। नमो नमः। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम स्वस्ति प्रजाभ्यः परिपालयन्तम् न्यायेन मार्गे न महिषं गोब्राह्मणेभ्यः शुभमस्तु नित्यम्। लोकाः समस्ताः सुखिनो भवन्तु, लोकाः समस्ताः सुखिनो भवन्तु। ओम देव शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापः
शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवा शान्ति ब्रह्म शान्तिः सर्वं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि ओम शान्तिः शान्तिः शान्तिः। नमस्कार नमो नमः। सर्वे अनम्यूट कुर्वन्तु विश्वमङ्गलां कल्याणार्थं प्रार्थनां करिष्यामः। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् शान्तिः शान्तिः शान्तिः। जयतु भारतम् जयतु संस्कृतम् जयतु ज्ञानम् जयतु जयतु विज्ञानम् जयतु व्यासस्य परिवार। नमो नमः। नमो नमः। ये